प्यारे बच्चों, अब हम आपकी पाठ्य पुस्तक का द्वितीय पाठ जो है चित्र पाठ उसका वाचन करेंगे। अस्तु। द्वितीयः थोड़ा धीरे पाठः चित्रपाठः अयं कः अयं राष्ट्रपिता मोहनदास करमचंद गांधी कथम अयं राष्ट्रपिता अयं वर्तमान भारत राष्ट्रस्य जनकः अस्ति कथम अयं प्रसिद्धः अयं सत्याग्रहेण अहिंसान्दोलनेन च परतन्त्रं भारतं स्वतन्त्रं अकारयत् अयं कः अयं अस्माकं राष्ट्रस्य तृतीयः राष्ट्रपतिः डॉक्टर जाकिर हुसैन महाभागः अस्य किं वैशिष्ट्यम् आसीत् अयं नूतनायाः प्राथमिक शिक्षा पद्धतेः विशेषज्ञः आसीत् अयं कः अयं भारतस्य एकादशः राष्ट्रपतिः डॉक्टर APJ अब्दुल कलामः अस्य जन्म कदा अभवत् अस्य जन्म 1931 तमे वर्षे अक्टूबर मासस्य 15 दिनाङ्के अभवत् अस्य जन्म तमिलनाडु प्रान्तस्य रामेश्वर नामके स्थाने अभवत् कथम अयं प्रसिद्धः अयं महान् वैज्ञानिकः अयं मिसाइल मैन इति नाम्ना प्रसिद्धः अभवत् अयं कः अयं डॉक्टर भीमराव अम्बेडकर महाभागः कथम अयं प्रसिद्धः स्वतंत्र भारतस्य संविधान निर्माणे अस्य अपूर्वं महत्वपूर्णं च योगदानं आसीत् इयं महाराज्ञी लक्ष्मीबाई किमर्थम् इयं प्रसिद्धा इयं लक्ष्मीबाई 1857 तमे वर्षे प्रथम स्वातंत्र्य संग्रामस्य वीरांगना आसीत् 23 वर्षायोः प्राप्ता इयं
प्रतिकर्तुं प्रयत्नवती रणक्षेत्रे वीरगतिं प्राप्तवती परञ्च यावत् जीवनम् आंग्ल शासकानां झांसी नगरस्य झांसी नगरातिक्रमणं झांसी नगर अतिक्रमणं न अंगीकृतवती इयं भारत कोकिला श्रीमती सरोजिनी नायडू महाशया कथम इयं भारत कोकिला इयं विदुषी कवयित्री सुमधुर भाषिणी च आसीत् इयं स्वतंत्र भारते उत्तरप्रदेशस्य प्रथमं राज्यपालपदम् अभूषयत् इयं प्रियदर्शिनी इंदिरा गांधी इयं कथं प्रसिद्धा इयं अस्माकं देशस्य प्रथम महिला प्रधानमंत्री आसीत् सर्वे जनाः इमां कुशल प्रशासिकारूपेण श्रद्धया स्मरन्ति इयं भारतानुरागिणी परमविदुषी डॉक्टर एनी बेसेंट महोदया अस्याः का विशेषता इयं जन्मना आंग्लदेशीया इयं हिंदू विश्वविद्यालयस्य निर्माणाय प्रभूतं धनं विस्तृतं भूखण्डं च अददात् अस्याः भाषणेषु रचनासु च संस्कृतवाङ्मयस्य संस्कृतभाषायाः च गौरवं प्रकाशितम् अस्ति इयं देशस्य स्वतन्त्रतायै महत्वपूर्णं योगदानं अकरोत् लखनऊ नगरं उत्तरप्रदेशस्य राजधानी अस्ति इदं प्राचीनं सुरम्यं च नगरं अस्ति अत्र बहूनि दर्शनीयानि स्थलानि सन्ति यथा रेजिडेंसी स्थलम् इमामबाड़ा भवनम सचिवालय भवनम आंचलिक विज्ञान केन्द्रश्च इदं किम्
इदं रेजिडेंसी स्थलम् अस्ति। इदं अस्माकं देशभक्तानां आत्मत्यागं स्मारयति। प्रथमे स्वतंत्रता संग्रामे 1857 तमे वर्षे भारतीयाः वीराः आङ्ग्लशासनस्य यदा विरोधम् अकुर्वन् तदा देशभक्ताः अत्रापि आङ्ग्लान् आक्रान्तवन्तः। अस्मिन् युद्धे राष्ट्रभक्तैः स्वरक्तं प्रवाहितं। तेषां त्यागेनैव स्वतन्त्रतायाम् एकं सोपानं निर्मितम्। इदं इमामबाड़ा भवनम् अतिमनोहरम् अस्ति। इदं अवध शासकानां स्मारकम् अस्ति। अस्य भवनस्य छदिः अतिविस्तृता अस्ति। इयं स्तम्भैः विनापि बहुकौशलेन निर्मिता अस्ति। अस्मिन् एकं विचित्रं सोपानमण्डलम् अस्ति। तत्र नवागन्तुकाः बहुधा मार्गं विस्मरन्ति। अतएव जनाः इदं भवनं भूलभुलैया इति वदन्ति। इदं सचिवालय भवनम् अस्ति। अस्मिन् भवने विधानसभायाः विधानपरिषदश्च अधिवेशनानि भवन्ति। अस्मिन् एव भवने स्थित्वा राज्यस्य मन्त्रिणः सचिवाः अन्ये च अधिकारिणः राजकार्यं सञ्चालयन्ति। सचिवालये एव उत्तरप्रदेश शासनस्य मुख्यः कार्यालयः अस्ति। इदं किम्? इदं आञ्चलिक विज्ञान केन्द्रम् अस्ति। किमर्थम्? इदं प्रसिद्धम्। इदं हि अनुभव आधारितम एक साथ बोलेंगे इसको। अनुभवाधारित शिक्षां प्रदानाय विख्यातं वर्तते। इदं केन्द्रं लखनऊ नगरस्य मध्ये स्थितम् अस्ति। अस्मिन् केन्द्रे अन्वेषणकक्षम् इति नाम्नः भवनम् अस्ति। अस्य कक्षे भूजलीयान्वेषणम्
साथ सभी लोगों ने इसका वाचन किया है। आप लोग भी बहुत बधाई के पात्र हैं। आप लोग भी थक गए होंगे, मैं भी थक गई हूँ। बहुत सारा वाचन है ये, और आप लोग इसको अच्छे से तैयार कर लीजिएगा, जो भी बच्चे प्रतियोगिता के लिए तैयारी कर रहे हैं। अस्तु।